ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्त्यसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। नमः पद्मावत्यै। ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ನೇರ ಪ್ರಸಾರವನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಶ್ರೀನಿವಾಸ ದೇವರೊಂದಿಗೆ ವಿವಾಹವನ್ನು ಮಾಡಿಕೊಳ್ತಕ್ಕಂತಹದ್ದು. ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಅರ್ಚಕವರೇಣ್ಯರು ಈ ಶುಭ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ತದಂಗವಾಗಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿರುವಂತಹದ್ದು. ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯ ನಂತರ ಸ್ಥಳಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಕಲ್ಯಾಣಿ ಕಮಲೆ ಕಾಂತೆ ಕಲ್ಯಾಣ ಪುರನಾಯಿಕೆ ಕಾರುಣ್ಯ ಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೆ ಎಂಬುದಾಗಿ ಕಾರುಣ್ಯ ಕಲ್ಪಲತಿಗಳಾದಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಬಹಳ ಭಕ್ತಿಯಿಂದ ನಮಿಸುತ್ತಾ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇರುವಂತಹದ್ದು. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ ಎನ್ನುವ ಕಾರ್ಯಕ್ರಮವಿರುತ್ತದೆ. ಅದೇ ರೀತಿಯಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ತಾರೆ. ರಕ್ಷಾಬಂಧನ ಅಂತ ಹೇಳ್ತಾರೆ, ಪ್ರತಿಸರ ಬಂಧನ ಪೂಜೆ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಹೇಳ್ತಾರೆ, ಕಂಕಣ ಧಾರಣೆ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮವನ್ನು ಹೇಳ್ತಾರೆ. ಅದಾದ ನಂತರ ಯಜ್ಞೋಪವೀತವನ್ನು ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಅರ್ಪಿಸುವಂತಹದ್ದು ಯಜ್ಞೋಪವೀತ ಧಾರಣೆ, ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸಿಕೊಡುತ್ತಾರೆ. ತದನಂತರ ತಾಯಿಗೂ ಹಾಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯ ಪುನಂತು ರಾಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ಸದಾದ್ಯಾಮಗಂ ಹಿರಣ್ಮಯಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಭೂತಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ಇಂದ್ರಸ್ವನೀತಿ ಸಹಮಾ ಪುನಾತು ಸೋಮಸ್ವಸ್ತ್ಯ ವರುಣಃ ಸಮೀಚ್ಯ ಯಮೋ ರಾಜಾ ಪ್ರವೃಣಾಭಿಃ ಪುನಾತು ಜಾತವೇದಮೋರ್ಜಯಂತ್ಯ ಪುನಾತು ಭೂರ್ಭುವಸ್ವಃ ತಚ್ಛಂಯೋರಾವೃಣೀಮಹೇ गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः. वरुणस्य सुषुभानस्य सधेन्द्रियं वीर्यं परापतते तत्सगं षड्भिरणसमसर्पते तत्सगं सुभागं सगं सत्त्वं
अग्निना देवेन प्रथमे हन्नन प्रायुङ्क्त सरस्वत्या वाचा द्वितीये सवित्रा प्रसवेन तृतीये ओष्णा वसुधिश्चतुर्थे बृहस्पतिना ब्रह्मणा पञ्चमे इन्द्रेण देवेन षष्ठे वरुणेन स्वया देवतया सप्तमे सोमेन राज्ञा अष्टमे चक्रारूपेण नवमे विष्णुना यज्ञेनाप्नोत् तत्सर्वं सर्वो भवन्ति इन्द्रियमेव तद्वीर्यं यजमानाप्नोति पूर्वापूर्वावेदिर्भवति इन्द्रियस्य वीर्यस्यावरुद्धि पुरस्तादुपसदागं सौम्येन प्रचरति सोमो वैरेतोधाः वेद एव तद्दधाति अन्तरात्वास्तेन वेद एव हितं वष्टारूपाणि करोति वरिष्ठात् वैष्णवेन यज्ञो वैष्णः यज्ञ एवान्ततः प्रतिष्ठति तामिवा एतत् कुर्वन्ति यत्सद्यो दीक्षयन्ति सद्यस्तोमं क्रीणन्ति पुण्डरिस्वजां वयत्सत्यजामित्वायाम् अङ्गिरसत्त्ववर्गं लोकयन्तः अप्सुदीक्षा तपसि प्रावेशयन् तत्पुण्डरीकमभवत् यत्पुण्डरिस्वजां प्रयच्छति साक्षादेव दीक्षा तपसि अवरुन्धे दशभिर्वत्सधरैः सोमं क्रीणाति दशाक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे मुष्करा भवन्ति सेन्द्रत्वाय दशपेयो भवति अन्नाद्यस्यावरुद्धै ततं ब्राह्मणा पिबन्ति तदा यः पुरुषस्तदेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति सप्तदशग्रस्तोत्रं भवति सप्तदश प्रजापतिः प्रजापतेराप्तिः प्राकाशावद्भर्यवे ददाति प्रकाशमेवैनं गमयति सृजमुद्गात्रे देवास्मै वासयति रुक्मकं होत्रे आदित्यमेवास्मा उन्नयति अश्वं प्रस्तोतप्रतिहर्तृभ्यः प्राजापत्यो वाश्वः प्रजापतेराप्तिः द्वादशपष्टौ हि ब्रह्मणे आयुरेवावरुन्धे वशां मैत्रावरुणाय राष्ट्रमेव वश्यकः ऋषभं ब्राह्मणाच्छगुंसिने राष्ट्रमेवेन्द्रियाव्यकः वाससीनेष्टापौतृभ्यां पवित्रे एवास्यैते सूर्यवाचितमच्छावाकायाम् अन्तत एव वरुणमवयजते अनड्वाहमग्निधे वह्निर्वा अनड्वान् वह्निरग्नीत् वह्निनैव वह्नियज्ञस्यावरुन्धे इन्द्रस्य सुषुवाणस्य त्रेधेन्द्रियं वीर्यं परापतत् भृगस्तृतीयमभवत् श्रायन्तीयं तृतीयं सरस्वती तृतीयं भार्गवो होता भवति श्रायन्तीयं ब्रह्मसामं भवति वारवन्तीयमग्निष्टोमसामं सारस्वतीरपो गृह्णाति इन्द्रियस्य वीर्यस्यावरुद्धि श्रायन्तीयं ब्रह्मसामं भवति इन्द्रियमेवास्मिन् वीर्यग्श्रयति वारवन्तीयमग्निष्टोमसामम् इन्द्रियमेवास्मिन् वीर्यं वारयति ईश्वरो वा एष दिशो नोन्मदितोः यन्दिशो नव्या स्थापयन्ति दिशामवेष्टयो भवन्ति दिक्ष्वेव प्रतिष्ठत्यनुन्मादाय पञ्चदेवता यजति पञ्चदिशः दिक्ष्वेव प्रतिष्ठति अविशो अविषयिष्ठावार्हस्पत्यमभिघारयति यजमानदेवत्यो वै बृहस्पतिः यजमानमेव तेजसा समर्थयति आदित्यां मलहां गर्भिणीमालभते मारुतीं वृष्णिं वष्ठौहीं विशञ्चैवास्मै राष्ट्रं च समीची दधाति आदित्यया पूर्वया प्रचरति आरुत्योत्तरया राष्ट्र एव विषमनुबध्नाति उच्चैरादित्याया आश्रावयति उपागुंसुमारुत्यै तस्माद्राष्ट्रं विषमति वदति गर्भिण्यादित्या भवति इन्द्रियं वै गर्भः राष्ट्रमेवेन्द्रियाव्यकः गर्भा मारुति यद्वै मरुतः विषमेव निरिन्द्रियामकः देवासुराः संयत्ता आसन् ते देवाश्विनो पूषन् वाचः सत्यकं सन्निधाय अनृतेनासुरानभ्यभवन् ते स्विभ्यां पूष्णे पुरोडासं द्वादशकपालन्निरवपन् ततो वै ते वाचः सत्यमवारुन्धत यदस्मिभ्यां पूष्णे पुरोडासं द्वादशकपालन्निर्भवति अनृतेनैव भ्रातृव्यानविभूय वाचः सत्यमवरुन्धे सरस्वते सत्यवाचे चरं पूर्वमेवोदितम् उत्तरेणाभिगृह्णाति
सवित्रे सत्यप्रसवाय पुरोडा संवादसकपालं प्रसूच्यै दूतान् प्रहिणोति आविद एता भवन्ति आविदमेवैनं गमयन्ति अथो दूतेभ्य एव न छिद्यते श्रद्धन्वगं सुष्ठदतिर्दक्षिणा समृद्ध्यै आग्नेयमष्टाकपालं निर्वपति तस्मात् शिशिरे गुरुपञ्चाला प्राञ्चो यान्ति सौम्यञ्चरं तस्मात् वसन्तं व्यवसायादयन्ति सावित्रन्वादशकपालं तस्मात् पुरस्ताद्यवानाकं सवित्रा विरुन्धते आर्हस्वत्यञ्चरं सवित्रैव विरुध्या ब्रह्मणाय बाना ददते वाष्ट्रमष्टाकपालं रूपाण्येव तेन कुर्वते वैश्वानरं द्वादशकपालं तस्माज्जघन्येनैदाघे प्रत्यञ्चः कुरुपञ्चालायान्ति सारस्वतञ्चरं निर्वपति तस्मात् प्रावृषि सर्वा वाचो वदन्ति औष्णेन व्यवस्यन्ति मैत्रेण कृषन्ते वारुणेन विधृता आसते क्षैत्रपत्येन वाचयन्ते आदित्येनादधते मासिमास्येतानि हवीगंषि निरूप्यानीत्याहुः तेनैवर्तोऽन्प्रयुङ्क्त इति असो खल्वाहुः कस्संवत्सरं जीविष्यतीति षडेव पूर्वेद्युर्निरूप्यानि षडुत्तरेद्युः तेनैवर्तोऽन्प्रयुङ्क्ते दक्षिणो रथवाहनवाहः पूर्वेषां दक्षिणा उत्तरेषां संवत्सरस्यैवान्तौ युनक्ति सुवर्गस्य लोकस्य समष्ट्यै इन्द्रस्य सुषुभानस्य दशधेन्द्रियं वीर्यं परापतत् स यत्प्रथमं निरष्टीवत् तत्फलमभवत् यद्वितीयं तद्बदरं यत्तृतीयं तत्कट्कन्धो यन्नस्तः ससिगुंहः यदक्षयोः शार्दूलः यत्कर्णयोः सबृकः यवूर्ध्वः ससोमः यावाची सासुराः त्रयाः सक्तवो भवन्ति इन्द्रियस्यावरुद्ध्यै त्रयाणि लोमानि विषमेवावरुन्धे त्रयो ग्रहाः वीर्यमेवावरुन्धे नाम्ना दशमी नव वै पुरुषे प्राणाः नाभिर्दशमी प्राणा इन्द्रियं वीर्यं प्राणानेवेन्द्रियं वीर्यं यजमान आत्मन् धत्ते श्रीसेन क्लीबाच्छष्पानि क्रीणाति न वा एतद्यो न हिरण्यं यत्शीसं न स्त्रीण पुमान् यत्क्लीबः न सोमो न सुराः यत्सौत्रामणिसमृद्ध्यै स्वात्वीन्द्वा स्वादुनेत्याह सोममेवैनां करोति सोमो अस्यश्विभ्यां वच्चस्व सरस्वत्यै वच्चस्वेन्द्राय सुत्राम्ने वच्चस्वेत्याह एताभ्यो केशा देवताभ्यः पच्यते तिस्रस्वगं सृष्टा वसति तिस्रो हि रात्रिः क्रीतः सोमो वसति पुनातु देवरिश्रुतमिति यजुषा पुनाति व्यावृत्यै पवित्रेण पुनाति पवित्रेण हि सोमं पुनन्ति वारेण शश्वदातनेत्याह वारेण हि सोमं पुनन्ति वायुपोदपवित्रेणेति नैतया पुनीयात् यरद्धाख्येषा अतिपवितस्यैतया पुनीयात् कुविदङ्गेत्यनिरुक्तया प्राजापत्यया गृह्णाति अनिरुक्तप्रजापतिः प्रजापतेराप्तिः एकयर्चा गृह्णाति एकदैव यजमाने वीर्यं दधाति अश्विनन्दोम्रमा लभते अश्विनौ वै देवानां भेषजो ताभ्यामेवास्मै भेषजं करोति सारस्वतं मेषं वाग्वै सरस्वती वाचैवैनं भिषज्यति ऐन्द्रं शभगंसेन्द्रत्वाय यत्रिषयोपेष्वालभेद अहिर्धास्मा इन्द्रियं वीर्यं दध्यात् भ्रातृव्यमस्मै जनयेत् एकयोपालभते एकदैवास्मिन्निन्द्रियं वीर्यं दधाति आस्मै भ्रातृव्यं जनयति नैतेषां वसूनां पुरोडासा भवन्ति यः पुरोडासा ह्येते युवकं सौराममस्विनेति सर्वदेवत्ये याज्यानुवाक्ये भवतः सर्वा एव देवता प्रीणाति ब्राह्मणं परिक्रीणीयादुच्छेषणस्य पातारं ब्राह्मणोऽख्याहुत्या उच्छेषणस्य पाता यदि ब्राह्मणं न विन्देत् वल्मीकवपायामवनयेत् सैव ददप्रायश्चित्तिः यद्वै सौत्रामन्यै विरुद्धं तदस्यै समृद्धं नानादेवत्याः पशवश्च पुरोडासाश्च भवन्ति समर्थै
ऐन्द्रः पशूनामुत्तमो भवति ऐन्द्रः पुरोडासानां प्रथमः इन्द्रिये एवास्मै समीची दधाति पुरस्तादनु याजानां पुरोडासै प्रचरति असवो वै पुरोडासाः असूनेवावरुन्धे ऐन्द्रमेकादशकपालं निर्वपति इन्द्रियमेवावरुन्धे सावित्रं द्वादशकपालं प्रसोच्यै वारुणं दशकपालम् अन्तत एव वरुणमवयजते पटभा दक्षिणाम् उत वा एषास्वकं सूते उताश्वतरम् उत सोम उत सुराः यत्सौत्रामणि समृद्ध्यै पार्हस्पत्यं वसं चतुर्समतिपवितस्या लभते ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैव यज्ञस्य विरुद्धमवयोपति पुरोडासवानेष वसद्भवति न ह्येतस्य ग्रहं गृह्णन्ति सोमप्रतीका पितरस्तृप्नुतेति सदा तृण्णायागं समवनयति सदायुः पुरुषस्य तेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति दक्षिणेऽग्नौ जुहोति पापवस्य तस्य व्यावृत्यै हिरण्यमन्तराधारयति भूतामेवैनाञ्जुहोति सतमानं भवति सदायुः पुरुषः सतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति यत्रैव सदा तृण्णान् धारयति तन्निदधाति प्रतिष्ठित्यै पितॄन् वा एतस्येन्द्रियं वीर्यं गच्छति यगं सोमोऽति पवते तृणायाज्यानुवाक्याभिरुपतिष्ठते यदेवास्य पितॄनिन्द्रियं वीर्यं गच्छति तदेवावरुन्धे तिसृभिरुपतिष्ठते इति एवायितो लोके पितरः तानेव प्रीणाति अथो त्रीणि वै यज्ञस्येन्द्रियाणि अध्वर्यरोता ब्रह्मा उपतिष्ठन्ते तान्येव यज्ञस्येन्द्रियाणि तैरेवास्मै भेषजं करोति अग्निष्टोममग्र आहरति यज्ञमुखं वा अग्निष्टोमः यज्ञमुखमेवारभ्य साममाक्रमते अथैषो विषेचनीयश्चतुस्त्रिगं स पवमानो भवति त्रयस्त्रिगं सद्वै देवताः ता एवाप्नोति प्रजापतिश्चतुस्त्रिगं सः तमेवाप्नोति सगुंसर एष स्तोमा नाम यथा पूर्वं यद्विषमा स्तोमाः एतावान् वै यज्ञः तावान् पवमानाः अन्तश्लेषनं वा अन्यते यत्समाः पवमानाः तेन सगुंसरः तेन यथा पूर्वम् आत्मनैवाग्निष्टोमेन नह्नोति आत्मना पुण्यो भवति प्रजानामेवैतेन सूयते यन्ति वा एते यज्ञमुखात् ते सम्भात्याक्रन्ने यदा अपवस्ववाचो अग्रिय इति तेनैव यज्ञमुखान्नयन्ति अनुष्टक्प्रथमा भवति अनुष्टकोत्तमा वाग्वा अनुष्टक वाचैव प्रयन्ति वाचोद्यन्ति उद्वतीर्भवन्ति उद्वद्वा अनुष्टुभो रूपम् आनुष्टुभो राजन्यः तस्मादुद्वतीर्भवन्ति सूर्यनुष्टकोत्तमा भवति स्वर्गस्य लोकस्य सन्तत्यै यो वै सवादेति नैनगं सवोपनमति यस्तामभ्ययेति पापीयान् सुषुवानो भवति एतानि खलु वै सामानि यत्पृष्ठानि भवन्ति तैरेव सवान्नैति प्रतीचीन स्तोमो भवति इममेव तेन लोकं प्रत्यवरोहति अथो अस्मिन्नेव लोके प्रतिष्ठत्यनुन्मादाय इयं वैरजताम् असौ हरिणी यद्रुक्मो भवतः आभ्यामेवैनमुभयतः परिगृह्णाति वरुणस्य वा अभिषिच्यमानस्यापः इन्द्रियं वीर्यं निरघ्नन्
तत्सुवर्णकं हिरण्यमभवत् यद्रुक्ममन्तर्दधाति इन्द्रियस्य वीर्यस्यानिर्घाताय शतमानो भवति शतक्षरः सदायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति आयुर्वै हिरण्यम् आयुष्या एवैनमभ्यतिक्षरन्ति तेजो वै हिरण्यं तेजस्या एवैनमभ्यतिक्षरन्ति वर्चो वै हिरण्यं वर्चस्या एवैनमभ्यतिक्षरन्ति अप्रतिष्ठितो वा एष इत्याहुः यो राजसूयेन यजत इति यदा वा एष एतेन द्विरात्रेण यजते अथ प्रतिष्ठा अथ संवत्सरमा आप्नोति यावन्ति संवत्सरस्याहोरात्राणि तावतीरेतस्य स्तोत्रीयाः अहोरात्रेष्वेव प्रतिष्ठति अग्निष्टोमपूर्वमहद्भवति अतिरात्रौ उत्तरं नानैवाहोरात्रयो प्रतिष्ठति पौर्णमास्यां पूर्वमहद्भवति यष्टकायामुत्तरं नानैवार्धमासयोः प्रतिष्ठति अमावास्यायां पूर्वमहद्भवति उद्दृष्ट उत्तरं नानैव मासयोः प्रतिष्ठति अथो खलु ये एव समानपक्षे पुण्याहे स्यातां तयोः कार्यं प्रतिष्ठित्यै अपशव्यो द्विरात्र इत्याहुः द्वेह्येते छन्दसि गायत्रं च त्रैष्टुभं च जगति मन्तर्यन्ति न तेन जगति कृतेत्याहुः यदेनान्तृतीयसवने कुर्वन्तीति यदा वा येषा हीनस्याहद्भजते साह्नस्य वासहन् सवनम् अथैव जगति कृता अथ वसव्यः युष्टिर्वा एष द्विरात्रः एवं विद्वान् द्विरात्रेण यजते एवास्मा उच्छति अथो तम एवावहते अग्निष्टोममन्तताहरति अग्निः सर्वात् देवतास्वेव प्रतिष्ठति श्रीगुरुभ्यो नमः हरिः ओम् बिभ्रान् मृगद्भ्यो दशोम्यं मध्याय ददत्यज्ञपात अविकृतं वाताजोतो यो आभिरक्षादित्पना अप्रजा पुपोषपुरुधा विराजते उदत्यं जातवेदसं देवं वाहन्ति केतवाः दृशे विश्वा सूर्यं येना आपावकचक्षसा भुरण्यं तञ्जनाौ अनु तं वारुणपश्चात् देव्या अध्वर्यो आगातग्रथेन सूर्यत्वजा मध्वा आयज्ञगमं जात तं प्रत्नथाजं वेनश्च ओदयच्छित्रं देवानाम् आन इला आभिर्वितथेदत्तविश्वानादस्य विता देवजेतो अपि यथा आजुबानो मत्सादानो विश्वं जगातपित्तमानीषा यदत्तगच्छावित्रकन्नुदगाभिसूर्या सर्वं तदेन्द्रदेवते तरनर्विश्वतर्सतो ज्योतिष्कृतादिसूर्या विश्वमाभाशिरोचनं तत्सूर्यस्य देवत्वं नन्माहित्वं मध्यागतोर्वितातग्गसञ्जाभार यदेदयुक्तहरितस्ततस्तादाद्रात्रीवासत्तनुते मत्मे तन्मित्रश्च वरोणश्चाभिचक्षे सूर्योरूपं गणतेऽध्योरुपस्ते अनन्तमन्यदृशादस्य पादकष्टमन्यद्धरितः सम्भारन्ते वन्महाौ आसि सूर्यबला आदित्यमहाौ आसि महस्ते ततो माहिमापानस्तते एव महाौ आसि वत्सोर्यस्रवास महाौ आसि सत्रादे एव महाौ आसि मन्नादेवानामसूर्यपुरोहितविभज्यधरदाभ्यं श्राजन्तैव सूर्यं विश्वेदन्द्रस्य वक्षता वसोर्जाते जनामान ओजसा प्रतिभागं नदीदिमा अद्यादे एवावदेता सूर्यश्च निरग्ग आदप्रभृता निरावद्यात् तन्नो मित्रो वरो नो मामहन्तामदे दस्यन्धु पृथिवीव दद्यौः आकष्टेन रजस वर्तमानो निवेशयन्नमतं मर्त्यञ्ज हिरण्यजेन तवितारथेन देवो जाति भुवनानि पश्यन् समास्त्वाग्निर्तवो वर्धयन्तु संवत्सरार्षयो जाने सत्य संदिव्येन देदिहिरोचनेन विश्वा आभाहि प्रतिशतदस्रः सञ्चेद्यस्वा अग्ने प्रजाबोधयेन मुच्चादिष्टमहते सौभागाय
माचारिषतपसत्तादे अग्ने ब्रह्माणस्ते अससः सन्तमान्ये त्वामग्ने वृणते ब्राह्मण इमे शिवो अग्ने संवराने भवानः सपत्रानो अभिमातधित्यस्वे गजे जाहक्यप्रायच्छन् इहैवाग्ने अधिदारयार्यं मात्वा निक्रन्पोर्वचितानिकारिणाः क्षत्रमग्ने श्रियमामत्ततोभ्यापसत्तावर्धदान्ते अनृतः क्षत्रेण अग्ने स्वायुस्सग्गरापश्वमित्रेण अग्ने मित्रधेयतस्व स जातानां मध्यमस्थाय धिराज्ञामग्ने विहव्यो देदिः अतिनिह अतिश्रद्धाच्चत्यमत्तरातिमग्ने विश्वाक्यग्ने दुरितादगत्वातात्वम्भ्यग्गसकवेरग्गरयिन्दाः अनादृश्यो जातवेधा अनिष्टता विरालग्ने क्षत्रवृद्धिः विश्वाचा अप्रमञ्जन्मानोषेर्भयशिवाभिरद्यपरे पाहिनो वृदे बृहस्पते तवितर्बोदयेनग्गसग्गसीतं जित्सन्तराग्गसग्गशीषाधि वर्धयेनं महते सौभागाय विश्वाय नमनो मदन्तु देवाः अमुत्र भूजातदयत्यमत्य बृहस्पते अभिधत्ते रमुञ्जः प्रत्यौगतामच्युनामच्युमत्वाद्देवानामग्ने विषजातिभिः उद्भयं तमासस्परिः स्वपश्यन्त उत्तारम् एवं देवत्रा सूर्यमगन्मज्योतिरुत्तमाम् ऊर्ध्वाश्च सपितो भवन्त्यूर्ध्वा शुक्रादो चेज्ञः द्युमत्तामासु प्रत्येकस्य सूनोः समिद्धो अञ्जन्कृतारं मतीनाङ्घृतमग्ने मधुमत्पिण्डमानः वाजीवहन् वाजिनं जातवेदो देवानां वक्षे प्रियमासदस्तम् घृतेनाञ्जन् सम्पतो देवजानान् प्रजानन् वा जप्येतदेवान् अनत्वादप्ते प्रदिशसचन्दाङ्गस्वधामत्मै यजमानाय देहि हेड्डच्च वाजं नादच्च समञ्जप्ते अग्न्यष्ट्वा देवैर्वसभिस्सजोषा अप्रीतं वह्निं वहतु जातवेदाः तीर्णं बर्हिः सुष्ठरे माजुषानोर्पतु प्रधामानं पृथिव्याम् देवेभिर्युक्तमदेति सजोषास्योनं गृह्वानासो विचेदधतु एतावुवशुभगा विश्वरूपाविपक्षो विश्वयामाना उदातैः विश्वासते कवरः शुम्भमानाद्वारो देवी शुप्रायणा भवन्तो अन्तरामित्रावरो नाचरन्ते मुखं यज्ञानाभिसंविधाने उषादावाग्गसुगिरण्यसो जल्पे रतश्च योना जगदादयामि देवो पश्यन्तौ भुवानान् विश्वा अभिप्रयं चोदाना वामिमानाहोता राज्योतिप्रदिशादिसन्ता आदित्यैर्नो भारते वट्टयज्ञगदरस्तते जगरुद्रैर्ना आवेत लोप उतावतभिस्तजोषा यज्ञन्नो देवेरमुते एडदत्ता तुष्टा वीरं देवकामं जजानत्तोट्टुरर्वाजायत आदुरद्वाः तोट्टेदं विश्वं भुवानं जजानवः कर्तारामः यक्षहोतः अश्वोगितेरत्मन्यातमत्त उपादेवारुदसप्पादायेत अनस्पदर्देवलोकं प्राजारन्नग्निना हव्यास्वादितारे वक्षते प्रजापातेस्तपासावावृधानः सद्यो जातो दाजुषे यज्ञमग्ने स्वाहागतेन अभिषा पुरोगाय इदाध्या अभिरादन्तु देवाः केतं कृण्वन्ना केतवेपेशो मर्या अपेशसे समषद्भिरजायथाः श्रीमोदस्येव भवति प्रदेकं यद्धर्मे यादे समधामुपस्थे अनाविध्यया तन्वाजयत्वद्गत्तावर्माणो महिमापे भट्टो धन्वानाका धन्वाना जिञ्जाजयमधन्वाना तीव्राः समतो जयेम धनशत्रोरपकामं करुणाति धन्वाना सर्वा प्रतिधो जयेम
ते आचरन्ते समाने वजोषामाते वा पुत्रं विवृतामुपस्थे अपसत्रोऽन्विध्यताङ्गसंविधाने पात्रे यमे विस्फुरन्ते अमित्रान् यत्सम्भूतं भूतं क्षेत्रकेतः प्रभानाभान् सम्भाव्य ज्योतिष्मागस्तेजस्वानादवग्रस्तवन्नभितवन्ने ओषधोजमानस्तो भवस्तो भवान् कल्याः
యౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్యభారంబు నిలుప పతి మదన సుఖ రాజ్యభారంబు నిలుప
केतन कृण्वन्ना केतवेपेशो मर्या अपेतसे समुषद्भेरजायथाः धीमोदस्येव भवति प्रत्येकं यद्धर्मे याते समदामुपस्थे अनाविद्धया तन्वाजयत्वग्सत्त्वावर्माणो महिमापे वर्तो धन्वानाका धन्वानाजञ्जायेमधन्वाना ते अव्राः समदो जयेम धनःशत्रोरपकामुं कृणोति धन्वाना सर्वा अप्रतितो जयेम ते आचरन्ति समाने वयोषा माते वा पुत्रं बिभृतामुपस्थे अपशत्रून्विध्यताङ्गसंविधाने आत्रे यमे विस्फुरन्ति अमित्रान् रक्षन्ति वेदागने कन्त्यकर्णं प्रयग्सखायं परिरस्वजाना योषे वसन्ते विततादितन्वन्ध्या यज्ञसमाने पारयन्ति अहिरिव भोगै पर्येति बाहं जाजाहेतिं पारिबाधमानः हस्तघ्ना विश्वा वजुनान विद्वान् पुमान् पुमाग्सम्परेपादविश्वतः पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा।
ಓಂ